अस्यां संस्कृत ईपीजी पाठशालायां भवतीनां च स्वागतम्। अहं डॉक्टर शीतलाप्रसाद शुक्लः सहाचार्यः पुराणेतिहास विभागस्य श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठं नवदेहली। अद्य वयं प्राचीनभारतस्य इतिहासः संस्कृतिश्च इति विषये अन्तर्गतत्वेन मौर्यसाम्राज्यात् वर्धनसाम्राज्यपर्यन्तम् अध्ययनं करिष्यामः। एते विषयाः अस्मिन् पाठे प्रस्तोष्यन्ते। मौर्यसाम्राज्यं शुङ्गवंशः, कण्वंशः, सातवाहनवंशः, यवनाक्रमणं, शकराज्यानि, कुषाणवंशः, गुप्तकालः, हूणाक्रमणं, वर्धनसाम्राज्यं, दक्षिणभारतस्य इतिहासः, तत्र चालुक्यवंशः, राष्ट्रकूटाः, पल्लववंशः, चोलवंशः, कामरूप, काश्मीरौ, बृहत्तरभारतं च इति। मौर्यसाम्राज्यस्य स्थापना भारतीय इतिहासे युगान्तकारिणी आसीत्। निर्विवादरूपेण भारतस्य विशालक्षेत्रे महाशक्तिमतः साम्राज्यस्य स्थापना अभूत्, यस्य पुष्टिः पाश्चात्यविद्वद्भिः अपि अनुभूयते। कौटिल्यकृतेन अर्थशास्त्रेण तथैव ग्रीकराजदूत मेगास्थनीजः इत्यस्य इंडिका पुस्तकस्य उद्धरणैः तत्कालीनव्यवस्थायाः, विश्वासानां, राजनीतेः, सामाजिकसंरचनायाः प्रामाणिकं विवरणं प्राप्यते। पाश्चात्यविचारकाणां मतेन अपि अस्मात् कालात् भारतीयइतिहासस्य तिथिक्रमादयः निश्चेतुं शक्यन्ते। तैः चन्द्रगुप्तमौर्यः भारतस्य प्रथमः सम्राट् इत्याभिधानेन सम्बोध्यते। प्रजाभिरपि शब्दादीनाम् अस्थिरतायाः पश्चात् स्थैर्यम् अनुभूतम्। मौर्यसाम्राज्यं। मौर्यसाम्राज्यस्य संस्थापकः शाक्यानां मौर्यकुले लब्धजन्मा वैभवहीनः क्षत्रियः आसीत्। कतिपयग्रन्थेषु सा शूद्रकुलोत्पन्नः अपि कथितः। सिकन्दरस्य आक्रमणस्य पश्चात् असन्तुष्टानां पाञ्चालप्रदेशस्य जातीनां सङ्गठनं कृत्वा सः प्रथमं ग्रीकशासकान् देशात् बहिः निस्सारयत्। तत्पश्चात् पर्वतीयजातीनां सहायतया मगधं विजितवान्। भीषणसङ्घर्षे मगधराजः घनानन्दः सपरिवारः विनष्टः। चाणक्यस्य कूटनीत्याः प्रवर्तकोऽपि दिवङ्गतः। चाणक्यः चन्द्रगुप्तस्य गुरुः, प्रधानमन्त्री च आसीत्। 22 ईस्वी पूर्वे चन्द्रगुप्तः मगधसिंहासने राज्याभिषिक्तः। चन्द्रगुप्तस्य शासनव्यवस्थायाः विषये द्वे प्रमुखे स्रोतसि वर्तते। मेगस्थनीज राजदूतस्य इंडिकायाः उद्धरणानि, कौटिल्यस्य अर्थशास्त्रं च। तस्य काले पाटलिपुत्रस्य शोभा अलौकिकी आसीत्। राजप्रासादः विशालः, भव्यः, चाकचक्यमयः चासीत्। मेगस्थनीजः पाटलिपुत्रं पालिवोब्रोथा नाम्ना अस्मरत्। 18 विभागाध्यक्षैः स राज्यं करोति स्म। राज्यं 4 प्रान्तेषु विभक्तमासीत्। प्रान्तं जनपदेषु जनपदः, स्थानीयेषु स्थानीयः, द्रोणमुखेषु द्रोणमुखं, खर्वाटकेषु खर्वाटिकः, संग्रहणेषु संग्रहणं, ग्रामेषु व्यवस्थितमासीत्। गुप्तचरविभागः सुस्पष्टा दृश्यते स्म। दुर्गराष्ट्र, खनिं, सेतु, वनवणिक, पथव्रजाः, सप्तैतानि
राजकीये आगम साधनानि अवर्तन्त। स्मिथ महोदया तस्य राज्यम् अकबरादपि विशालतरं सुगठितरं च अमन्यत। सः 24 वर्षपर्यन्तं राज्यम् अलङ्करोत्। तत्पश्चात् 98 उत्तर 200 ईस्वी पूर्वे बिन्दुसारः राज्यारोहणं कृतवान्। तस्य काले तक्षशिला विद्रोहो अभवत्। अयम् अशोकः शमितवान्। केचित् इतिहासज्ञाः मौर्यसाम्राज्यस्य दक्षिणविस्तारस्य श्रेयः बिम्बिसाराय प्रयच्छन्ति। सः अमित्रघातः इति विरुद्धम् अधारयत्। बिम्बिसारस्य पश्चात् उत्तराधिकारयुद्धे विजयी भूय स्वनवनवति भ्रातॄन् निहत्य अशोकः मगधसिंहासनम् आरूढवान्। तत्पश्चात् सः काश्मीरं विजितवान्। राज्ये आरोहणस्य 8मे वर्षे सः भीषणयुद्धे कलिङ्गम् अजयत्। तस्मिन् युद्धे लक्षाधिकाः जनाः मृताः। तं रक्तपातं दृष्ट्वा सः बौद्धधर्मम् अङ्गीकृतवान्। अहिंसाव्रतम् अपालयत्। क्रमशः सः भिक्षुचर्यां गृहीत्वा यथाशक्ति बौद्धधर्मं प्रचारयत्। सा जनसाधारणस्य भाषायां शिलास्तम्भादिषु धर्मसिद्धान्तान् अंकितवान्। तस्य समये तृतीया बौद्धसङ्गतिः अभूत्। त्रैविष्टिप्, चीन, जापान, सिंहल देशेभ्योऽपि धर्मप्रचारकान् प्रैषयत्। तस्य पुत्रः महेन्द्रः, पुत्री सङ्घमित्रा च एतदर्थं सिंहलद्वीपं गतवन्तौ। सा भारतवर्षे धर्मप्रचाराय 84 स्तूपानां निर्माणम् अकारयत्। 32 उत्तर 200 ईस्वीये पूर्वे अशोकः स्वर्गं प्राप्तवान्। तदनन्तरं तस्य पुत्रः कुणालः राजा अभूत्। तत्पश्चात् दशरथ सम्प्रति शालीशुक, देववर्मा, शतधनुः च अपि राजपदवीम् अलङ्कृतवन्तः। परन्तु योग्य उत्तराधिकारी अभावे अशोकस्य अहिंसानीत्याः सीमान्तप्रदेशे यवन आक्रमणैश्च मौर्यसाम्राज्यं जर्जरीभूतम्। अन्ते यस्य वंशस्य शासकं बृहद्रथं निहत्य तस्य ब्राह्मणमन्त्री पुष्यमित्रशुङ्गः राज्यमकरोत्। मौर्याणां शासने वास्तुकलाया व्यापारस्य उद्योगानां विशिष्टोन्नतिः दृश्यते। साहित्यस्य विशेषता बौद्धसाहित्यस्य तु अयं स्वर्णकालः एव। शुङ्गवंशः अन्तिमं मौर्यशासकं बृहद्रथं निहत्य पुष्यमित्रः शुङ्गवंशम् अस्थापयत्। तदनन्तरं स्वकूटनीत्या विदर्भशासकं यज्ञसेन पराजित्य तस्य राज्यम् अध्यकरोत्। तस्य काले यवनाक्रमणम् अपि अभवत्। तस्य पौत्रः वसुमित्रः तान् पराजितवान्। विदर्भ यवन जयोपलक्ष्ये सः 2 वारम् अश्वमेधम् अयजत्। तस्य काले एव महर्षि पतञ्जलिः महाभाष्यं विरचितवान्। सः वैष्णवधर्मानुयायी आसीत्। परन्तु तस्य काले एव प्रसिद्धबरहुतस्तूपः निर्मितः। सा 37 वर्षपर्यन्तं मगधं शासितवान्। तदनन्तरम् अग्निमित्र, सुचेष्ट, वसुमित्र, अद्रक, देवभूति इत्यादि नृपाः 370 ईस्वीये पूर्वपर्यन्तं शासनारूढा अभवन्। शुङ्गवंशस्य 10 शासकैः 85 उत्तर 100 ईस्वीये पूर्वतः 370 ईस्वीये पूर्वपर्यन्तं 12 उत्तर 100 वर्षाणि शासनं
संचालितं कर्णोवंशः शुंगवंशस्य नृपं देवभूतिं निहत्य तस्य मन्त्री वसुदेवः कर्णवंशस्य शासनम् अस्थापयत्। तस्य वंशस्य वसुदेव, भूमिमित्र, नारायण, सुशर्मन् चेति चत्वारः शासकाः 45 वर्षपर्यन्तं राज्यम् अकुर्वन्। तेषां शासनकालः 270 ईस्वी पूर्वतः 27 ईस्वी पूर्वपर्यन्तम् अवर्तत। सातवाहनवंशः आन्ध्रवंशस्य सिन्धुकः, शिमुकः व सुशर्मणं निबध्य मगधम् अधिकृतवान्। तदनन्तरं तस्य भ्राता कृष्णः, तत्पश्चात् तस्य पुत्रः शातकर्णी राज्यम् अकरोत्। शातकर्णी अनेक युद्धानां विजेता, अश्वमेधद्वयस्य कर्ता च आसीत्। प्रथमशताब्द्यां हालनाम्ना राज्ञा गाथा सप्तशती विरचिता। षडुत्तर-100 ईस्वीयवर्षे गौतमीपुत्रः शातकर्णी सिंहासनम् आरूढवान्। नासिक अभिलेखानुसारेण सः शक, यवन, पल्लव आदीनां विनाशं कृत्वा स्ववंशं पुनः प्रतिष्ठितम् अकरोत्। सः शक नृपान् अपि पराजितवान्। यज्ञश्री शातकर्णी 65 ईस्वी उत्तरतः 95 ईस्वी उत्तरपर्यन्तं भूमिं शासितवान्। तृतीय ईस्वी पर्यन्तमस्य वंशस्य शासनं समाप्तम्। राजतन्त्रात्मके शासने अपि सातवाहनशासकाः स्वेच्छाचारिणः न अवर्तन्। समाजे आर्थिकसम्पन्नता आसीत्। ब्राह्मणधर्मः राजधर्मः आसीत्। साञ्चीस्तूपः अस्य कालस्यैव कृतिः। गुणाढ्यस्य बृहत्कथाया कालो अप्यशेषः। वैक्ट्रियातः यवनाक्रमणं 6 ईस्वी पूर्वे अन्तियोकस् तृतीयेन भारतभूमिः आक्रान्ता। तदनु देमेत्रियस् गान्धार, पाञ्चाल, सिन्धुप्रदेशानां बृहद्भूभागम् अधिकृतवान्। अस्य वंशस्य शक्तिमान् शासकः मिलिन्दः बौद्धधर्मं स्वीकृतवान्। सः बहून् बौद्धमठस्तूपविहारान् निर्मापयत्। तत्पश्चात् शकः तान् अधिकृतवन्तः। शकराज्यं मध्य एशियातः यूची जात्या बहिष्कृतः शकः 670 ईस्वी पूर्व भारतं प्रविष्टवान्। प्रथम शक विजेता माउस राजाधिराजेति विरुद्धम् अधारयत्। शकशासकाः स्वराज्यं क्षत्रपेषु विभज्य शासनं कुर्वन्ति स्म। कालान्तरे कुषाणैः तेषां सत्ता समाप्ता। उज्जयिन्याः क्षत्रपः सर्वाधिकाः शक्तिशालिनः अवर्तन्त। 100 ईस्वी पूर्वे ते तत्र राज्यं स्थापितवन्तः। यष्टन्, जयदामन्, रुद्रदामनादयः तेषां प्रसिद्धाः क्षत्रपाः अविद्यन्त। अस्य वंशस्यान्तिमं शासकं रुद्रदामन् तृतीयं पराजित्य चन्द्रगुप्तद्वितीयः शकानां मूलोच्छेदनम् अकरोत्। कालान्तरे शकशासकाः भारतीयसंस्कृति धर्मं च स्वीकृत्य अत्रत्या यो अभवन्। अद्यापि शकसंवत् यो राष्ट्रीयसंवत्रूपेण स्वीक्रियते। केचित् विद्वांसः राजपुत्राणाम् उत्पत्तिः शकेभ्यः यो मन्यन्ते। कुषाणवंशः कुषाणः यूची जातेः एका शाखा मन्यते। मध्य एशियायां बुखून जात्या पराजिताः कुषाणाः भारतं प्रविष्टवन्तः। कुषाणवंशस्य प्रथमशासकः कुजूल कदफिस् यवनशक्तिं नाशितवान्।
युचि जाते अन्यः शाखा विजितवान्। तस्य पुत्रः बिम्कद्फिस् पाञ्चाल सिन्ध उत्तर प्रदेश भूभागम् आक्रान्तवान् नाशितवान्। युचि जाते अस्या शाखा विजितवान्। तस्य पुत्रः बिम्कद्फिस् पाञ्चाल सिन्ध उत्तर प्रदेश भूभागान् आक्रान्तवान्। सः शैवधर्मानुयायी आसीत्। तदनु 870 ईस्वी वर्षे कनिष्क प्रथमः राजपदवीम् अलङ्कृतवान्। सः काश्मीरम् उत्तरभारतं चीनदेशमपि अजयत्। कनिष्कः बौद्धधर्मम् अङ्गीकृतवान्। पुरुषपुरे प्रसिद्धस्तूपं निर्मापितवान्। चतुर्थीं बौद्धसंहिताम् अकारयत्। प्रसिद्धः विद्वान् अश्वघोषः आयुर्वेदाचार्यः चरकः तस्य यो सभारत्ने आस्तां। सः कठोरशासकः परन्तु धार्मिकदृष्ट्या सहिष्णुरासीत्। विद्वद्भिः सः द्वितीयः अशोकः इति रूपेण स्मर्यते। सः 23 वर्षपर्यन्तं शासनम् अकरोत्। असन्तुष्टमन्त्रिणां षड्यन्त्रैः कनिष्कः मारितः। तदनु वासिष्क हुविष्क कनिष्क द्वितीयः राज्यमारूढवन्तः। वासुदेवः अस्य वंशस्य अन्तिमः शासकः आसीत्। पार्शिकाक्रमणैः कालान्तरे कुषाणसाम्राज्यं छिन्नं भिन्नं। गुप्तकालः श्रीगुप्तः गुप्तवंशस्य संस्थापकः कस्यचित् सामन्तश्चासीत्। सा मृगशिखावने बौद्धमन्दिरमेकं निर्मापयत्। तस्य पुत्रः घटोत्कचः अभवत्, यः महाराजः इत्युपाधिं धारयत्। तत्पश्चात् 20 उत्तर 300 ईस्वी वर्षे चन्द्रगुप्त प्रथमः मगधराज्यात् कुषाणानां शासनं समाप्य सिंहासनं मारूढवान्। सा गुप्तसंवत् प्राचालयत्। लिच्छवी राजकुमारी कुमारदेव्या विवाहं कृत्वा राजनैतिकस्थितिः सुदृढाम् अकरोत्। प्रयागः साकेतं मगधः च तस्य राज्यम् अभिद्यन्त। सा गुप्तवंशस्य प्रथमः स्वतन्त्रशासकः आसीत्। सा महाराजाधिराजः इत्युपाधिम् अधारयत्। तत्पश्चात् 35 उत्तर 300तमे ईस्वी वर्षे तस्य पुत्रः समुद्रगुप्तः राजसिंहासनम् अलङ्करोत्। तस्य विजयानां विस्तृतं विवरणं प्रयागस्तम्भे हर्षेणकृत प्रशस्तिभिः ज्ञायते। केचित् विद्वांसः तस्य तुलनां नेपोलियन् महाशयेन सह कुर्वन्ति, परन्तु नेपोलियन् तस्य तुलनायां कुत्रचिदपि न तिष्ठति। तस्य उत्तराधिकारी क्लीवः रामगुप्तः आसीत्, यस्य ज्ञानं विशाखदत्तस्य देवीचन्द्रगुप्तनाटकेन कतिपयमुद्राभिश्च भवति। शकराजात् पराजितः सा सन्धिमूलेन स्वपत्नीं ध्रुवदेवीं शकनृपाय दातुम् अङ्गीकृतवान्। तस्य भ्राता चन्द्रगुप्तः शकराजं निहत्य ध्रुवदेवीं च संरक्ष्य स्ववंशगौरवं रक्षत्। तदनु रामगुप्तं निहत्य सा सिंहासनम् अधिकृतवान्। ध्रुवदेव्यै महादेवीपदं प्रायच्छत्। चन्द्रगुप्तयो इतिहासप्रसिद्धः शकारिः विक्रमादित्यश्च मन्यते। शिथिलराज्यं सा सुदृढम् अकरोत्। दिल्लीस्थेन मेहरौली स्तम्भेन तस्य विजयानां विषये ज्ञायते। सा न केवलं महान् विजेता अपितु कुशलशासको अप्यासीत्। चन्द्रगुप्तः द्वितीयः महान् विजेता, कुशलशासकः, साहित्यप्रेमी, उदारः, सहिष्णुश्च आसीत्। तस्य सभायां नवरत्नानि अविद्यन्त। कालिदासस्य उपस्थितिः अपि तत्र मन्यते। सा विष्णुभक्त आसीत्, परम भागवतः इत्युपाधीन अलङ्कृतः। प्रसिद्धः चीनीयात्री फाह्यानः तस्य काले भारतमागच्छत्। तत् शासनव्यवस्थाम् अतीव प्राशंसत्। चन्द्रगुप्ते
दिवंगते तस्य पुत्रः कुमारगुप्तः 14 उत्तर 400 ईस्वी वर्षे राजपदमलङ्कृतवान्। तस्य काले पुष्यमित्राणाम् आक्रमणम् अभवत् यत् तस्य सुयोग्यपुत्रेण स्कन्दगुप्तेन शान्तं। 55 उत्तर 400 ईस्वी वर्षे सा परलोकं गतः। कुमारगुप्तस्य पश्चात् स्कन्दगुप्तः राज्यसिंहासनम् आरूढवान्। स्वल्पकालान्तरे यो हूणैः पश्चिमोत्तरसीमा आक्रान्ता वीरतापूर्वकं तान् विजित्य भारतभूमें बहिष्कृत्य सा विक्रमादित्य उपाधिम् अधारयत्। 67 उत्तर 400 ईस्वी वर्षे सा परलोकम् अवाप्तवान्। तदनन्तरं पुरगुप्त, नरसिंहगुप्त, कुमारगुप्त, द्वितीय बुद्धगुप्त, भानुगुप्तादयः गुप्तवंशस्य शासकाः अभवन्। अन्ततः योग्योत्तराधिकारिणाम् अभावेन हूणाक्रमणैः राजकलैः सीमान्तशासकानां स्वातन्त्र्येण गुप्तसाम्राज्यं विनष्टम्। गुप्तकालः भारतीय इतिहासस्य स्वर्णयुगं कथ्यते। कालोऽयं नैतिक बौद्धिक सांस्कृतिक भौतिक उन्नतयाः पराकाष्ठायाः आसीत्। गुप्तशासकाः स्वप्रजाः पितृवत् अपालयन्। अमरसिंहः, भारविः, विशाखदत्तः, सुबन्धुः, बुद्धघोषः, वसुबन्धुः, दिङ्नागः, सिद्धसेनः, भद्रबाहुः द्वितीयः इत्यादयः लेखकाः गुप्तकालस्य रत्नानि। आर्यभट्टीय बृहत्संहितादि ज्योतिषग्रन्थानाम् अष्टाङ्गयोग, हृदय, हस्त्युपवेदादि आयुर्वेदग्रन्थानां रचना अभूत्। दशपुरस्य उच्चप्रसादः, धमेखस्तूप, मेहरौलीस्तम्भादयः वास्तुकलायाः निदर्शनानि, अजन्ता एलोरा बाघादि गुहासु चित्रकलाप्रमाणानि अद्यापि प्रशस्यन्ते। ब्राह्मणधर्मानुयायिनः गुप्तशासकाः अन्यधर्मान् प्रति सहिष्णुता नीतिम् अधारयन्। आर्थिकसम्पन्नतायाः काल आसीत्। चीन, फारस आदिभिः वैदेशिकव्यापारः भवति स्म। विदेशेष्वपि भारतीयधर्मप्रचारकाः अगच्छन्। हूणाक्रमणं, क्रूरनिर्दयी बर्बरहूणाः स्कन्दगुप्तेन पराजिताः। 50 वर्षपर्यन्तं भारतभूमिं नापश्यन्, परन्तु 15 उत्तर 500 ईस्वी वर्षे तोरमाणस्य नेतृत्वे ते पुनः आक्रमणम् अकुर्वन्। निर्बल भानुगुप्तः तान् रोद्धुम् अक्षमः आसीत्। सः मालवा, गुर्जर, सिन्ध, राजस्थान, पाञ्चाल पर्यन्तं भूमिम् अधिकृतवान्। तस्य मृत्योः पश्चात् क्रूरः मिहिरकुलः उत्तराधिकारी अभवन्। सः अनेक बौद्धमठान् नाशितवान्, बौद्धभिक्षून् जीवितवान् एव प्राज्वालयन्। गुप्तशासकः बालादित्यः तं विजितवान्। पराजितः सः कश्मीरं पलायितः। वर्धनसाम्राज्यं, षष्ठशताब्द्यां भारतस्य उत्तरक्षेत्रे पञ्चराज्यानि अवर्तन्त। मगधे गुप्तवंशस्य एका शाखा राज्यं करोति स्म। मालवादेशे यशोधर्मणा स्वतन्त्रराज्यं स्थापितं। वल्लभीराज्यस्य स्थापना सेनापति भट्टारकः अकरोत्। कानिकुब्जे मौखरीवंशस्य गृहवर्मणः राज्यम् आसीत्, येन हर्षस्य भगिन्या विवाहो अभवत्। थानेश्वरे पुष्यभूतिः वर्धनसाम्राज्यं स्थापितवान्। पुण्यभूतेः वंशजः प्रभाकरवर्धनः आसीत्, यः गुर्जरप्रदेशं मालवाप्रदेशं च विजितवान्। तस्य द्वौ पुत्रौ आस्तां, राज्यवर्धनो हर्षवर्धनं च। राज्यवर्धनः शशाङ्केन छलेन निहतः। तदनु सिंहासनम् अधिरूढं हर्षः स्वस्थितिं सुदृढां कृत्वा सा कामरूपस्य भास्करवर्मणः सहायता शशाङ्कस्य शक्तिं
नाशितवान्। तदनुसारसत्मण्डलं गौड़प्रदेशं कानिकुब्जं पूर्वोत्तरभारतम् उत्कलञ्च अजयत्। इत्थं सा सकलोत्तरपथनाथः अभवत्। तत्कालीन दक्षिणापथस्य स्वामिनं पुलकेशिन् द्वितीयम् आक्रमत, परन्तु असफली भूत्वा सन्धिम् अकरोत्। सः योग्यशासकः कुशलप्रबन्धकः च आसीत्। तेन न केवलम् उत्तरभारतम् एकतासूत्रे ग्रथितं, परन्तु एतादृशानि जनकल्याणकार्याणि कृतानि यत् तस्य तुलना अशोकेन सह क्रियते। 41 वर्षपर्यन्तं शासनं कृत्वा हर्षः दिवङ्गतः। तत्पश्चात् उत्तरभारतं लघु लघु राज्येषु विभक्तं। सः उत्तरभारतस्य अन्तिमः हिन्दूसम्राट् कथ्यते। दक्षिणभारतस्य इतिहासः। अतिप्राचीनकालादेव दक्षिणभारते मानवसभ्यतायाः प्रमाणानि उपलब्धानि। रामायणकाले तत्र जनजातिभिः सह राक्षससंस्कृतेः प्रचार आसीत्। महाभारते अपि दक्षिणभारतीयराज्ञाम् उल्लेखः प्राप्यते। महाकविकालिदासेन रघुवंशे पाण्ड्यनरेशानां नामोल्लेखः कृतः। तेषु एव तिरुवल्लुवरमहाकाव्ये त्रिक्कुरल् ग्रन्थः वर्तते, यः तमिलवेद इति नाम्ना प्रसिद्धः। पुनश्च सातवाहन नृपाणां प्रभुत्वे अन्यानि लघुराज्यानि पराभूतानि। सातवाहनवंशः उत्तरे तथैव दक्षिणे अपि विस्तृतः आसीत्। तृतीयशताब्द्यां सातवाहनसाम्राज्यस्य पतने जाते दक्षिणभारते अनेक लघुराज्यानाम् उद्भवः सञ्जातः। येषु चोल, चालुक्य, राष्ट्रकूट, पल्लव राज्यानि प्रमुखानि। येषु राज्येषु निरन्तरं सत्तासङ्घर्षं भवति स्म। चालुक्यवंशः। चालुक्यानां शाखाद्वयस्य उपस्थितिः प्राप्यते। वातापीस्थचालुक्यवंशः, कल्याणीस्थचालुक्यवंशः। वातापीस्थचालुक्यवंशस्य संस्थापकः जयसिंहः आसीत्। तस्य वंशे पुलकेशिन् प्रथमः अश्वमेधम् अयजत्। तस्य पुत्रः कीर्तिवर्मा प्रतापी नृप आसीत्। सः कोङ्कणस्य मौर्यान् वनवासिस्थकादम्बान् अजयत्। तस्य पुत्रः पुलकेशिन् द्वितीयः महान् विजेता महत्वाकांक्षी च आसीत्। सा राष्ट्रकूट, कदम्ब, गुर्जर, मालो नरेशान् अजयत्। हर्षवर्धनस्य दिग्विजयम् अरुणद। तस्य पुत्रः विक्रमादित्यः पल्लवान् अजयत्। तेषां राजधानी काञ्चीम् अध्यकरोत्। विनयादित्यः, विजयादित्यः, विक्रमादित्यादि द्वितीयः अस्य वंशस्य महत्वपूर्णराजानः अभवन्। अन्ततः कीर्तिवर्मणं द्वितीयं पराजित्य राष्ट्रकूटः इमं वंशं समाप्नुवन्। 90 उत्तर 1100 ईस्वी वर्षे वंशस्यान्तिमं शासकं सोमेश्वरं विजित्य देवगिरेः यादवैः वंशोऽयं समाप्तः। राष्ट्रकूटवंशः। अस्य वंशस्य प्रारम्भिकाः शासकाः दन्तिदुर्गः, कृष्णप्रथमः, गोविन्दप्रथमः, काकप्रथमः, इन्द्रराजद्वितीयोश्चासन्। दन्तिदुर्गः चालुक्यनरेशं कीर्तिवर्मणं द्वितीयं विजितवान्। कृष्णप्रथमः एलोरास्थशिवालयं निर्मापयत्। तत्पश्चात् ध्रुवनिरुपमः, गोविन्दतृतीयः, अमोघवर्णः प्रथमः, कृष्ण द्वितीयः, इन्द्रतृतीयः राजानो अभवन्। अमोघवर्णः 6 वर्षस्य अल्पवयसि सिंहासनम् आरूढवान्। वयस्को भूत्वा प्रश्नोत्तरमालिकां च अरचयत्। अन्तिमं शासकं काकद्वितीयं विजित्य चालुक्यनरेशः तैलपः राष्ट्रकूटवंशः निर्वापितवान्। इत्थं प्रायशः 16 शताब्दीपर्यन्तं दक्षिणपूर्वीद्वीपेषु भारतीयधर्मस्य प्रचारः किं वा धर्मराज्यमासीत्।
अद्यापि तत्र परम्परासु कलासु वास्तुकलासु प्रतिमासु भाषासु लोकगीतेषु लोकनृत्येषु भारतीय ज्ञान विज्ञान धर्म संस्कृतीनां प्रभावः स्पष्टतया अवलोक्यते। गुप्तकालः भारतीय इतिहासस्य स्वर्णयुगं कथ्यते। मौर्यसाम्राज्यस्य स्थापना भारतीय इतिहासे युगान्तकारिणी घटना आसीत्। विष्णुपुराणे मौर्यवंशावली, मत्स्यपुराणे आन्ध्रवंशावली, वायुपुराणे गुप्तवंशावली च साम्प्रतं पुरातत्त्वविद्भिः प्रामाण्यरूपेण स्वीक्रियन्ते। धन्यवादः।